प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्ल्याः भारतमण्डपम् इत्यत्र ऐषमः भारत टेक्स् इति कार्यक्रमम् उद्घाटयेत्। 50 घोषणानाम् अस्ति सम्भावना, अथ च विविधज्ञापनेषु भवेयुः हस्ताक्षराणि अपि अत्र। प्रधानमंत्री नरेंद्र मोदी दृश्य-श्रव्य माध्यमेन प्रायः 2,000 रेल संबद्धानाम् आधारभूत संरचनाश्रितानां परियोजनानां शिलान्यासम् अथ उद्घाटनं च कुर्यात्। सहैव असौ सार्धैकसहस्रसंख्याकानां मार्गाणां सेतुगतमार्गाणां च शिलान्यासमपि कुर्यात्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य राष्ट्रपतिभवनस्थे अमृतोद्याने एकदिवसीयस्य पर्पल फेस्ट इत्यस्य कुर्यात् उद्घाटनं। 10,000 दिव्यांगजनाः स्वसहयोगिभिः सह कार्यक्रमे अत्र भवेयुः सम्मिलिताः। सन्देशखाली स्थलं गच्छत् तथ्यान्वेषिदलं राज्यपालेन अमिलत्। स्वीयं निगडनम् अवैधं संसूचितं। राज्यपालेन तत्क्षणम् आरक्षिमहानिदेशकः वृत्तविवरणाय अस्ति आदिष्टः। दिल्ली मद्यनीतिगत भ्रष्टाचार प्रकरणे मुख्यमंत्री अरविंद केजरीवालः प्रवर्तन निदेशालयेन अद्य परिपृच्छायै स्यात् आहूतः। यतः प्रवर्तन निदेशालयेन सम्बद्धः 7मः अधिकृतसन्देशः तस्मै अस्ति प्रेषितः। ज्ञानवाप्याः व्यासगर्भगृहे पूजनमाश्रित्य इलाहाबादोच्चन्यायालयेन श्राव्येत अद्य विनिर्णयः अभिनवः कश्चन। उच्चन्यायालयेन पूर्वतः निर्णयः आसीत् सुरक्षितीकृतः। अथ क्रीडावार्ताक्रमे रांची निकषस्पर्धायाः चतुर्थे दिने अद्य भारतीयदलार्थं विजयाय अभीष्टाः इतोपि 52 धावनाङ्काः। एतेन सहैव स्यात् भारतस्य पार्श्वे निकषशृङ्खलायाम् अजेयाग्रसरत्वप्रापणावसरः। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्ल्याः भारतमण्डपम् इत्यत्र ऐषमः भारत टेक्स् इति कार्यक्रमम् उद्घाटयेत्। देशे आयोजयिष्यमाणे वस्त्रक्षेत्रसम्बद्धेषु वैश्विकस्तरीयकार्यक्रमेषु एषः बृहत्तमः कार्यक्रमः भवेत्। एतस्य आयोजनं फेब्रुवरी मासस्य 29 दिनाङ्कं यावत् भविष्यति। चतुर्दिवसीये कार्यक्रमे 3,30,000 प्रदर्शकाः, शताधिकेभ्यः देशेभ्यः 3,000 क्रेतारः अथ च 64,000 व्यापारिणः च सहभागितां करिष्यन्ति इति आकल्यते। प्रधानमंत्री नरेंद्र मोदी अद्य वीडियो कॉन्फ्रेंसिंग इति दृश्यश्रव्यमाध्यमेन 1,40,00,000 प्रायः 2,000 रेलसम्बद्धानाम् आधारभूतसंरचनाश्रितानां परियोजनानां शिलान्यासम् अथ उद्घाटनं च कुर्यात्। प्रधानमंत्री अमृत भारत स्टेशन इति योजनायाः अन्तर्गतं 53,500 रेलस्थानकानां पुनर्विकासाय शिलान्यासं कुर्यात्। एतदन्तर्गतं 27 राज्येषु केन्द्रशासितप्रदेशेषु च स्थितानाम् एतेषां रेलस्थानकानां पुनर्विकासः करिष्यते। आधुनिकयात्रिकेभ्यः सर्वसुविधाः तत्र उपपादिताः भवेयुः। दिव्यांगजनानाम् आनुकूल्यं मनसि निधाय एतानि स्थानकानि पुनर्विकसितानि करिष्यन्ते। स्थानकेषु च भवनानाम् आकृतयः, संरचनाः वा स्थानीयसंस्कृत्या रिक्थैः वास्तुकलाभिः च प्रेरिताः भवेयुः। प्रधानमंत्री मोदी अद्य TV9 नेटवर्क इत्यस्य व्हाट इंडिया थिंक्स टुडे इति वैश्विकसम्मेलने सहभागं कुर्यात्। एतस्मिन् अवधौ प्रधानमंत्री अनेकेषु महत्त्वपूर्णविषयेषु स्वीयविचारान् उपस्थापयेत्। TV9 नेटवर्क इत्यस्य वार्षिककार्यक्रमस्य व्हाट इंडिया थिंक्स टुडे इति वैश्विकसम्मेलनस्य अद्य द्वितीयं दिनम् अस्ति। एतस्मिन् हि सम्मेलने ऑस्ट्रेलिया देशस्य पूर्वप्रधानमन्त्री टोनी एबॉट इत्यसौ, विदेशमन्त्री डॉ एस जयशंकरः, केन्द्रीयमन्त्रिपदासीना स्मृति ईरानी अथ च केन्द्रीयमन्त्री अश्विनी वैष्णवः इत्येते सम्मिलिताः भवेयुः।
प्रधानमंत्री नरेंद्र मोदी चतुर्षु धामसु सप्तसु पुरीषु च अन्यतमायां द्वारकापुर्यां द्वारकाधीशस्य श्रीकृष्णस्य सश्रद्धं पूजनं ह्यः समनुष्ठितवान्। द्वारकापुर्यां स्थितं मन्दिरमेतत् भगवतः नारायणस्य विष्णोः वा अष्टमावतारभूताय श्रीकृष्णाय अस्ति समर्पितम् इति विदितवेदितव्यानां सुविदितमेव तथ्यमात्रम्। मन्दिरम् एतत् वस्तुतः तत्र गोमतीनद्याः तटे अरबसागरं च निकषा अवस्थितम् इत्यपि प्रसिद्धमेव। वस्तुतः पञ्चतलीयं मन्दिरम् अत्रत्यम् अत्यन्तं पुरातनम् अस्ति। यदीयं निर्माणं प्रथमतया श्रीकृष्णस्य वंशजैः कृतम् इति विश्वे बहुवर्षेभ्यः विश्वस्यते। अष्टमशताब्द्याः सनातनधर्मशास्त्रज्ञः सुप्रसिद्धः दार्शनिकः च आदिशङ्कराचार्यः एतस्य मन्दिरस्य दर्शनं कृतवान्। तावत् ह्यः प्रधानमन्त्री अद्यतनं तत्रत्यं शङ्कराचार्यं प्रणम्य आशीर्वादमपि आप्तवान् इति दृष्टिं गतम्। प्रधानमंत्री नरेंद्र मोदी गुजराते निर्मितस्य ओखाबेट इति स्थलद्वयसंयोजकस्य सार्ध-2 किलोमीटर मितस्य सिग्नेचर ब्रिज सुदर्शन सेतुम् उदघाटयत्। एतस्य निर्माणे प्रायः सहस्रकोटिरूप्यकाणां व्ययः जातः अस्ति। सौरोर्जा समन्वितौ सेतौ अत्र श्रीमद्भगवद्गीतायाः श्लोकाः, श्रीकृष्णस्य प्रतीकचिह्नानि यथा मयूरपक्ष सुदर्शनचक्रादीनि अंकितानि सन्ति। विश्व गायत्री परिवार पक्षतः आयोजिते परंपराश्रिते अश्वमेधयज्ञे प्रधानमन्त्रिणा नरेंद्र मोदिना दृश्यश्रव्य प्रणालिकया स्वीय संबोधनक्रमे सन्दिष्टं यदद्य गायत्री परिवारस्य अश्वमेधयज्ञः सामाजिकसङ्कल्पस्य महत्त्वपूर्णम् अभियानं जातमस्ति इति। एतस्य अभियानस्य माध्यमेन ये लक्षशः युवानः मादकद्रव्यप्रयोगात् अन्यद्दुर्व्यसनादिक्रमात् च समुद्धृताः भवेयुः अथ ततः तेषाम् असीमिता शक्तिः राष्ट्रनिर्माणे सर्वतः समुपयुज्येत। प्रधानमन्त्रिणा निरूपितं यत् युवानः एव अस्माकं राष्ट्रस्य भविष्यम् इति तु ध्रुवम्। आज गायत्री परिवार का अश्वमेध यज्ञ सामाजिक संकल्प का एक महाअभियान बन चुका है। इस अभियान से जो लाखों युवा नशे और व्यसन की कैद से बचेंगे, उनकी वो असीम ऊर्जा राष्ट्र के निर्माण में काम आएगी। युवा ही हमारे राष्ट्र का भविष्य है। युवाओं का निर्माण ही राष्ट्र के भविष्य का निर्माण है। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य राष्ट्रपति भवनस्थे अमृतोद्याने एकदिवसीयस्य पर्पल फेस्ट इत्यस्य उद्घाटनं कुर्यात्। एतस्मिन् अवसरे सामाजिक न्यायाधिकारिता मन्त्री अपि उपस्थितः भवेत्। कार्यक्रमे तावत् 10,000 दिव्यांगजनाः स्वसहयोगिभिः सह कार्यक्रमे सम्मिलिताः भवेयुः। एतस्य आयोजनं पण्डित दीनदयाल उपाध्याय राष्ट्रिय विकलांगता संस्थान इत्येतेन क्रियते इति ध्यानास्पदम्। दिल्ली मद्य नीतिगत भ्रष्टाचार प्रकरणे मुख्यमंत्री अरविंद केजरीवालः प्रवर्तन निदेशालयेन अद्य परिपृच्छायै आहूतः स्यात्, यतः प्रवर्तन निदेशालयेन सम्बद्धः 7मः अधिकृतसन्देशः तदर्थं पूर्वमेव प्रेषितः इति। अपराधविरुद्धां न्यायव्यवस्थाम् आलक्ष्य देशे सम्पूर्णतया परिवर्तनम् उपपादयितुम् अधिसूचिताः 3 नवीनाः विधयः नाम भारतीय न्यायसंहिता, भारतीय नागरिकरक्षासंहिता, भारतीय साक्ष्याधिनियमः च ऐषमः जुलै मासस्य प्रथमदिनाङ्कतः प्रवर्तिताः भविष्यन्ति। एते 3 अपि विधयः गतवर्षस्य डिसेम्बर् मासस्य 21तमे दिनाङ्के संसदः अनुमोदनं प्राप्तपूर्वाः, अथ च राष्ट्रपतिपदासीनया द्रौपदी मुर्मुवर्यया अपि गतवर्षस्य एव डिसेम्बर् मासस्य 25तमे दिनाङ्के एतेभ्यः विधिभ्यः
स्वसहमतिः प्रदत्ता आसीत्। केन्द्रीय गृहमन्त्रालयेन प्रवर्तितानां त्रयाणाम् अधिसूचनानाम् एतेषाम् अनुसारं नूतनविध्यन्तरभूतानि प्रावधानानि ऐषमः जुलै मासस्य प्रथमदिनाङ्कात् प्रवर्तितानि भविष्यन्ति। विधिगतानि प्रावधानानि एतानि वस्तुतः औपनिवेशिकयुगस्य भारतीयदण्डसंहितायाः अपराधविरुद्धप्रक्रियासंहितायाः अथ भारतीयसाक्ष्याधिनियमस्य च स्थाने प्रवर्तयिष्यन्ते। मोदी प्रशासनस्य कार्यकाले देशस्य प्रत्येकं क्षेत्रं निरन्तरं विकसितं जायमानमस्ति। नगरगतजनसंख्यायाः अथ च ग्रामगतजनसंख्यायाः विषये विविधयोजनाभिः दत्तेन दीयमानेन च विशेषावधानेन सुपरिणामाः आगम्यमानाः सन्ति। गतसत्रीयस्य गृहोपभोगव्ययसर्वेक्षणस्य प्रतिवेदनेन ज्ञायते यत् देशस्य ग्रामगतजनसंख्यायाः जीवनस्तरे तीव्रगत्या परिष्कारः जातः। ग्रामीणक्षेत्रेषु उपभोगक्षमता च प्रतिजनाश्रितायाधारेण संवर्धिता अस्ति। सर्वेक्षणानुसारेण प्रतिजनं मासिकगृहोपभोगव्ययः विगतसत्रापेक्षया गतसत्रे द्विगुणाधिकः जातः। दिल्ली विश्वविद्यालयः फेब्रुवरी मासस्य 24 दिनाङ्के 100तमं वार्षिकं दीक्षान्तसमारोहम् आचरितवान्। देशस्य उपराष्ट्रपतिः जगदीप धनखडः मुख्यातिथिरूपेण उपस्थितः आसीत्। सः 100तमस्य वार्षिकस्य दीक्षान्तसमारोहस्य अध्यक्षतां कृतवान्। एतस्मिन् काले उपराष्ट्रपतिना दिल्ली विश्वविद्यालयस्य छात्राणां सम्माननम् अपि कृतम्। समारोहं सम्बोधयन् उपराष्ट्रपतिः अवदत् यत् राष्ट्रत्वेन वयं शक्तिशालिनः भवेम, परन्तु जगत् अस्मान् कथं पश्यति इति अस्माभिः पूर्वम् अवगन्तव्यम्। अपि जगतः अस्माकं विषये भिन्ना धारणा अस्ति। अद्य भारतं प्रभावशालीरूपेण वैश्विकदेशः इति रूपेण उद्भूतः अस्ति। सः युवभ्यम् आह्वानं कृतवान् यत् प्राशासनिककार्यं विहाय भवदीय भविष्यं तु आजीविकाक्षेत्रे अपि अस्ति। सः युवभ्यः उद्यमी भवितुं बलं दत्तवान्। Bharat has expectations from you friends, not just as government servants, but as innovators, entrepreneurs and change makers. Our Amrit Kaal is just beginning. The launch pad for Bharat 2047, a future all of you will witness, my young friends, boys and girls. Some of us may not be around, but that future, I have no doubt, will be scripted by you. And India will be a global leader. एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।